संसर्गतोभिः ऋषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताग्रो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात्तात्मासि नित्यं ऋतं वह्नि सत्यं वह्नि अवब्रह्मा अवभक्तारम् अवस्रोधारम् ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तोऽध्यायते सर्वं जगदिदं तत्तत्तिष्ठति सर्वं जगदिदं तजलजमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं भूतानारे हितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वमिन्द्रः त्वमग्निः त्वमायुः सूर्यस्तं चन्द्रमाः त्वं ब्रह्मभूर्भुवस्सुमनाभवो गणादि पूर्वमुच्चारवर्णादीन्द्रधनन्तरम् अनुस्वारपरधराः अर्धेन्दुरहितं तदा तारेण युक्तौ ये तत्सममनुस्वरूपं गकारपूर्वरूपौ अकारमध्यमरूपौ अनुस्वारश्चान्तरूपौ बिन्दुरुत्तररूपौ नादसन्धातौ सगुंहिता सन्धिः सैसायनीरविद्या कनकनिधिः श्रीगायत्री छन्दः श्रीमहागणपतिर्देवता ओम नम गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं दुर्गन्धं विभ्राणं वा समन्वरम् अभयं वरदं हस्ते कृतानं मुदिगध्वजौ रक्तं लम्बोदरं सूत्रकर्णकं रक्तवार्षौ रक्तगन्धावलिताङ्गं रक्तपुष्पैर्भूषितौ भक्तानुकम्पितं देवं जगत्कारणमच्युतौ आविर्भूतस्य पुरुषात्मनौ एवं जायते यो नित्यं स योगी योगिनां परः ॐ नमो व्रातपतये ॐ नमो गणपतये ओम नमः प्रमदपतये ओम नमस्ते स्तुतं गोलराज ओम एकदन्ताय ओम विघ्नविनाशिने ओम शिवसुताय श्रीभद्रमूर्तये नमो नमः ये भगवन्वशितो यो धीते सद्ब्रह्मभूयाय कल्पते सदर्शमेकते सदर्शविघ्नेन बाध्यते सत्समहाभोगपादकाद्रमुच्यते प्रायमधीयानोऽधिपठनं पापं नाशयति प्रातरतीयानो रात्रिकृतं पापं नाशयति सायं प्रातःकयं जानो पापो पापो भवति धर्मार्थकाममोक्षं च विन्दते इदमदर्वशीरिडमनुस्साजनधेयं यो यदि स्वाहावनासति ब्रह्माध्याचरणं विद्याते नभिवेति कदाचनेति यो पूर्वा पुरेर्विजति सवैस्तवनोपमो भवति यो लाढैर्विजति सयसोमान् भवति यो मोदकसहस्रेण विजति सभान्यदबलमवाप्नोति यस्साद्यस्समन्धुर्विजति सर्वं लभते अष्टो ब्राह्मणान् सम्यक् जागयित्वा सूर्यवंशस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा दत्ता शुद्धमन्त्रो भवति महाविघ्ना आक्रमोच्यते महादोषा आक्रमोच्यते महापापा आक्रमोच्यते सर्वविद्भवति एवं वेदे विभृणते भद्रं कर्णे विसृणयाम देवाः भद्रं पश्येमाक्षभिर्यजन्ताः श्रीरङ्गैः सुप्रभाकुंसत्तनूभिः गृहेम देवहितं यदायुः स्वस्तिनयित्रो चक्रस्तवाः स्वस्तिनं पूषा विश्ववेदाः